ॐ लक्ष्मीदेवे नमः लक्ष्मी स्तोत्रम् जय पद्मपलासाक्षी जय त्वं श्रीपतिप्रिये जय मातर् महालक्ष्मी संसारार्णावतारिणी महालक्ष्मी नमस्तुभ्यं नमस्तुभ्यं सुरेश्वरी हरिप्रिये नमस्तुभ्यं नमस्तुभ्यं दयानिधे पद्मालये नमस्तुभ्यं नमस्तुभ्यं च सर्वदे सर्वभूतहितार्थाय वसुवृष्टिं सदा कुरु जगन्मात नमस्तुभ्यं नमस्तुभ्यं दयानिधे दयावती नमस्तुभ्यं विश्वेश्वरी नमस्तु ते नमक्षिरार्णवसुते क्षीरार्णवसुते वसुरुष्टे वसुहृष्टे नमस्तुभ्यं रक्ष मां शरणागतं रक्ष त्वं देवदेवेशी देवदेवस्य वल्लभे दरिद्रात्राहि मां लक्ष्मि कृपां कुरु ममोपरि नमस्त्रैलोक्यजननि नमः ब्रह्मादयो नमस्ते त्वं जगदानन्ददायिनी विष्णुप्रिये नमस्तुभ्यं नमस्तुभ्यं जगद्दिते आर्द्रहन्सी नमस्तुभ्यं समृद्धिं कुरु मे सदा अब्जवासे नमस्तुभ्यं चपलायै नमो नमः चञ्चलायै नमस्तुभ्यं ललितायै नमो नमः नमः प्रद्युं न जननी मातुस्तुभ्यं नमो नमः परिपालय भो मातर् मां तुभ्यं चरणागतं चरण्ये त्वं प्रपन्ननोऽस्मि कमले कमलालये त्रायित्रायि महालक्ष्मि परित्राणपरायणे पण्डित्यं शोभते नैव न शोभन्ते गुणानरे शीलत्वं नैव शोभेत महालक्ष्मी त्वया विना